गणनाथ सरस्वती रविशुक्र बृहस्पतीन् पञ्चैतान् संस्मरेन्नित्यं वेदवाणी प्रवर्तते। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। श्रीमद्योगेश्वरयाज्ञवल्क्याय नमः। सवित्रे श्रीसूर्यनारायणाय नमः। श्रीगुरुचरणकमलेभ्यो नमः। हरिः ॐ। भूर्भुवः स्वाहा। ॐ मनोज्योतिरिति मन्त्रस्य बृहस्पतिर्षिः बृहति छन्दः बृहस्पतिर्देवतार्धयन्यासे विनियोगः।